समुदाये उभयहेतुके फलप्राप्तिः परमाणुकारणवादिनः वैशेषिकाः निरस्ताः सौगताश्च जगतः परमाणुकारणत्वम् अभ्युपगच्छन्ति इति अनन्तरं तन्मते जगदुत्पत्ति तद्व्यवहारादिकं नोपपद्यते इत्युच्यते ते चतुर्विधाः केचित् पार्थिव आप्य तैजसवायवीय परमाणुसङ्घातरूपान् भूतभौतिकान् वाक्याश्चित्तचैत्यरूपाश्च आभ्यन्तरान् अर्थान् प्रत्यक्षानुमानसिद्धान् अभ्युपयति। अस्मिन् अधिकरणे बौद्धमतनिरासः क्रियते। सङ्गतिः स्वयमेव भाष्यकृता उक्ता। पूर्वाधिकरणे परमाणुकारणवादनिरासः कृता। इदानीमेव परमाणुकारणवादः निरस्यते। पूर्वस्मिन् अधिकरणे स्थिरपरमाणुकारणवादः निरस्तः। इदानीं तावत् क्षणिक परमाणुवादः निरस्यते। बौद्धाः चत्वारः भवन्ति। माध्यमिकाः, योगाचाराः, सौत्रान्तिकाः, वैभाषिकाश्च इति। पूर्वमेव इदं मया उक्तं स्यात्। अयं विभागः कथं जातः इति अत्रापि भावप्रकाशिकायां लिखितं वर्तते। केचित् माध्यमिकाः मध्यमां स्थितिम् आस्थिताः माध्यमिकाः सर्वं शून्यम् इति बुद्धेन उक्तम्। तत्र गुरुः एवम् उक्तवान्, तत्र यथा यथा विचारः क्रियते तथा तथा विशीर्यन्ते। विचारे क्रियमाणे विषयाः तावत् न तिष्ठन्ति। वयं वदामः किल, तर्कप्रतिष्ठानादपि विचारे क्रियमाणे सर्वत्र संशयः भवति। तदेव उच्यते शास्त्रज्ञानं बहुक्लेशं बुद्धेः चलनकारणम्। अतः सर्वं शून्यं बुद्धेन। कश्चित् बुद्धशिष्यः ओम् इति उक्त्वा उत्थितः। स उत्तमशिष्यः, परन्तु प्रश्नं न कृतवान् इति कृत्वा अधमशिष्यो। उत्तमशिष्यस्य किं लक्षणं? गुरुउक्ते अङ्गीकारः कर्तव्यः। उत्तमशिष्यस्य किं लक्षणं? गुरुउक्तौ इदं युज्यते वा न वा इति प्रष्टव्यं गुरोः सविधे। अतः सा मध्यमां स्थितिमास्थितः माध्यमिकः। अन्यः उक्तवान् सर्वं शून्यम् इति भवता उच्यते चेत् विज्ञानमपि न भवति, जगद अन्धतां येति, जगतः अन्ध्यं स्यात् इति प्रश्नं कृतवान्। अतः तेन परिचययोगः कृतः। गुरुत्वस्य शून्यत्वस्यापि स्वीकारः कृतः इति कृत्वा सः योगाचारः इत्युच्यते। तन्मतं योगाचारमतम् इत्युच्यते। अन्ये केचित् एवं वदन्ति, तत्र बाह्यपदार्थः नास्ति इति योगाचारमते। विज्ञानमेव वर्तते, बाह्यपदार्थाः न सन्ति। एकः आकारः उपलभ्यते, सः आकारः ज्ञानस्यैव न तु बाह्यपदार्थस्य इति रीत्या साकारविज्ञानवादः योगाचारः। परिचययोगः कृतः, गुरुति आचारोऽपि कृतः इति कृत्वा योगाचारः सः। तदनन्तरं तत्र बहु प्रश्नाः आसन्। तत्र इदं शास्त्रदीपिकायां सम्यक् अनुक्तम्। तत्र सहोपलम्भनियमेन अभेदः नील तद्धियोः
इति बाह्यपदार्थाः न सन्ति इति वादिनां मते नीलतद्धियोः अभेदः इत्युक्तम्। तदनन्तरं किञ्चित् विचारः कृतः। विचारे कृते नीलपदार्थः अस्ति नीलपदार्थः अस्ति एव, बाह्यपदार्थः अस्ति, सः बाह्यपदार्थः सर्वोऽपि क्षणिकः इत्यादिकं बहु विचारितम्। विचारिते कश्चित् पृष्टवान् सूत्रस्य अन्तं पृष्टवान्, सूत्रम् उपदेशः, उपदेशस्य अन्तं पृष्टवान् इति कृत्वा सौत्रान्तिका। तदनन्तरं कश्चित् किं कृतवान्, सौत्रान्तिकपक्षे बाह्यपदार्थः प्रत्यक्षो नास्ति, विज्ञानेन अनुमेयः बाह्यपदार्थः। सः पृष्टवान् विज्ञानेन अनुमेयः बाह्यपदार्थः भवता स्वीक्रियते, विज्ञानेन अनुमेयः बाह्यपदार्थः इत्युच्यते, बाह्यं वस्तु इत्युच्यते, विज्ञानेन अनुमेयम् इत्युच्यते, उभयं तु विरुद्धं वर्तते किल। इयं भाषा विरुद्धा। बाह्यम् इति कथनेनैव प्रत्यक्षत्वम् आयाति, अनन्तरं तस्य विज्ञान अनुमेयत्वमेव इति कथनं विरुद्धं किल। इयं विरुद्धा भाषा भवताम् इति कृत्वा विरुद्धा भाषा विभाषा, विभाषा इति यः उक्तवान् सः वैभाषिकः, विभाषां यः उक्तवान् सः वैभाषिकः। परन्तु आचार्यैः दत्तमुता किल व्याख्याने विभज्य वैभाषिकपक्षस्तु इति अनुवादः कृतः। विभज्य वैभाषिकपक्षः इति शब्दः तत्र प्रयुक्तः वर्तते, परन्तु भावप्रकाशिकायां वैभाषिकशब्दस्य एवं विवरणं कृतं वर्तते, कुत्रापि मूलग्रन्थे स्यात्। एवं चत्वारः बौद्धाः, तत्र केचित् तत्र वैभाषिकः जगतः प्रत्यक्षत्वं स्वीकुर्वन्ति, सौत्रान्तिकः बाह्यपदार्थं स्वीकुर्वन्ति, प्रत्यक्षत्वं नाङ्गीकुर्वन्ति। सौत्रान्तिकमते यः कश्चित् विशेषः, वैभाषिकमते यः कश्चित् विशेषः अस्मिन् सूत्रे मध्ये मध्ये उच्यते, अस्मिन् अधिकरणे मध्ये मध्ये उच्यते, इदम् अधिकरणम्। बौद्धमतनिरासकमपि सौत्रान्तिकवैभाषिकपक्षयोः निरासकमेव। योगाचारमतस्य निरासकम् अधिकरणम् अनन्तराधिकरणम्, तदनन्तराधिकरणे शून्यवादनिराकरणं क्रियते। सौगताः इति सुगतस्य अवलम्बिनः, सुगतावलम्बिनः, सुगतं ये अवलम्बन्ते ते सौगताः। धर्मज्ञः सुगतो बुद्धः, धर्मराज तथागतः। धर्मज्ञः किल सुगतो बुद्धः इति, सर्वज्ञसुगतो बुद्धः, सर्वज्ञसुगतो बुद्धः, धर्मराजः, सर्वज्ञसुगतो बुद्धः धर्मराजः तथागतः। तथा आगतः इति छेदः नास्ति, तथागतः इति एकं पदं। तथागतसम्प्रदायः इति उच्यते किल, गाथा तथागतानाम् इति, तथागतः इति बुद्धस्य नाम। अस्तु, सौगताः परमजगतः परमाणुकारणत्वम् इच्छन्ति इति तन्मतेपि जगदुत्पत्तिव्यवहारः तद्व्यवहारादिकं नोपपद्यते इति उच्यते। ते चतुर्विधाः। केचित् बौद्धाः पार्थिव, आव्य, तैजस, वायवीय, परमाणुसङ्घातरूपान् स्वीकुर्वन्ति। भूतभौतिकान्, बाह्यान्, चित्तचैत्यरूपान्, आभ्यन्तरान् अर्थान्, प्रत्यक्षानुमान सिद्धान् अभ्युपगच्छन्ति। पार्थिव, आव्य, तैजस, वायवीय, परमाणुसङ्घातः। तत्र सृष्टिः प्रकृतितः भवति इति ये वदन्ति ते प्रथमतः वायुं वदेयुः। ये तावत् परमाणुकारणवादिनः ते प्रथमतः पृथिवीं वदेयुः, यतः अन्ते वर्तमानं पृथिवी किल। तथा प्रक्रिया तैः नोच्यते, पृथ्वीतः सर्वम् आगच्छति इति तैरपि नोच्यते, तथैव लिख्यते तैः। प्रकृतिकारणवादे अत्यन्तं विस्तृता प्रकृतिः परिणमते।
परमाणुकारणवादे तत्र सूक्ष्मरूपाणि वस्तूनि बृहदाकारेण परिणमन्ति, बृहदाकारेण तत्र द्रव्यान्तरताम् आपद्यन्ते, असत्कार्यवादः। तत्र भूतभौतिकाम् इत्युच्यते। तत्र भूतभौतिकान् इत्यस्य अर्थः सङ्घातात् सङ्घातोत्पत्तिः इति तेषां प्रश्नः। एकः सङ्घातः, तस्मात् सङ्घातात् सङ्घातान्तरं जायते। प्रथमसङ्घातः भूतं, द्वितीयसङ्घातः भौतिकः। पृथिवी इति कश्चित् सङ्घातः, तस्मात् सङ्घातात् पार्थिवपदार्थः। तथैव चित्तचैत्तिकरूपं, चित्तं ज्ञानसन्तानः, चैत्तं रागादिः इति प्रत्यक्ष अनुमानसिद्धान् अभ्युपगच्छन्ति वैभाषिका। अन्ये तावत् वाक्यानर्थान् सर्वान् पृथिव्यादीन् विज्ञानानुमेयान् वदन्ति। तेपि भूतभौतिकान् चित्तचैत्तान् अङ्गीकुर्वन्ति, परन्तु बाह्यपदार्थाः प्रत्यक्षाः न इति तेषां मतं सौत्रान्तिकानाम्। अपरे तावत् विज्ञानमेव परमार्थसत्, अर्थशून्यं विज्ञानमेव परमार्थसत्। बाह्यार्थास्तु स्वाप्नार्थकल्पा इत्याहुः। अर्थशून्यं विज्ञानमेव परमार्थसत्, बाह्यार्थास्तु स्वाप्नार्थकल्पाः इत्याहुः। स्वाप्नार्थकल्पाः बाह्यार्थाः इति आहुः। तयोप्येते स्वाभ्युपगतं वस्तु क्षणिकमाचक्षते। ज्ञातं वा, ये केचित् बाह्यपदार्थं न स्वीकुर्वन्ति, तेपि ज्ञानसन्ततिं स्वीकुर्वन्ति किल। ज्ञानं तु क्षणिकं तेषां वर्तते। मुक्तभूतभौतिकचित्तचैत्यव्यतिरिक्तम् आत्म आकाशादिकं स्वरूपेणैव नानुमन्यते। आत्मादित्यपदार्थः नास्ति, विज्ञानसन्तानः एव आत्मा। आकाशः अतिरिक्तपदार्थः नास्ति, आकाशे एव नास्ति। आकाशे एव नास्ति बौद्धमते। आकाशे च अविशेषादि सूत्रम् आगच्छति। अन्ये तु सर्वशून्यत्वेन सङ्गिरन्ते। तत्र ये वाक्यार्थ अस्तित्ववादिनः ते तावत् निरस्यन्ते। वाक्यार्थ अस्तित्ववादिनः सौत्रान्तिकाः वैभाषिकाश्च ते अत्र निरस्यन्ते। के च एव मन्यन्ते रूप रस स्पर्श गन्धस्वभावाः पार्थिवाः। स्पष्टमस्ति। पार्थिवाः परमाणवः। रूप रस स्पर्श स्वभावाश्च आप्याः परमाणवः। रूप स्पर्श स्वभावाः तैजसः परमाणवः। स्पर्श स्वभावाश्च वायवीयाः परमाणवः। पृथिवी तेजो वायुरूपेण संबन्ध्यन्ते। पृथिवी अपु तेजो वायुरूपेण संबन्ध्यन्ते। ज्ञातं वा। तेभ्यश्च पृथिव्यादिभ्यः शरीरेन्द्रियविषयरूपसङ्घाताः भवन्ति। पृथिवी संबन्ध्यन्ते इत्यस्य अर्थो वा। संबन्ध्यन्ते नाम संहतिं प्राप्नुवन्ति। संहतिः तमिळ् ஒன்று சேரதுன்னு அர்த்தம். சம்பன்யந்தே நாம சமூகம் समूहरूपाः भवन्ति तथा। तेभ्यश्च पृथिव्यादिभ्यः शरीरेन्द्रियविषयरूप संघाताः भवन्ति। तेभ्यश्च पृथिव्यादिभ्यः शरीर इंद्रिय विषयरूप संघाताः भवन्ति। शरीरम् इंद्रियं विषयः इति पृथक् पृथक् संघातः मया उक्तं किल। भूतसंघातः कथ्यते, भौतिकसंघातः शरीरमिति भौतिकसंघातः, इन्द्रियमिति भौतिकसंघातः, विषयः इति भौतिकसंघातः। तत्र च शरीरान्तर्वर्ती ग्राहक अभिमानारूढः विज्ञानसंतान एव आत्मत्वेन अवतिष्ठते।
तथैव सर्वः लौकिकव्यवहारः प्रवर्तते। तत्र च शरीरान्तर्वर्ती ग्राहक अभिमान आरूढ विज्ञानसन्तान एव आत्मत्वेन अवतिष्ठते। ज्ञायते वा? विज्ञानसन्तानः आत्मा। सः कीदृशः? शरीरान्तर्वर्ती ग्राहक अभिमान आरूढः। शरीर अन्तः वर्ती ग्राहक अभिमान आरूढः। ग्राहकत्वेन अभिमन्यते। ग्राहकत्व प्रकारक भ्रम विषयः इत्यर्थः। ग्राहकत्व प्रकारक भ्रम विषयः इत्यर्थः। ज्ञातं वा? ग्राहकत्व प्रकारक भ्रम विषयः विज्ञानसन्तान एव आत्मत्वेन अवतिष्ठते। विज्ञानसन्तानः एव आत्मत्वेन अवतिष्ठते। तथैव सर्वो लौकिकव्यवहारः प्रवर्तते। तथैव सर्वः लौकिकव्यवहारः प्रवर्तते। सर्वोऽपि लौकिकव्यवहारः केन प्रवर्तते? सर्वोऽपि लौकिकव्यवहारः तथैव प्रवर्तते। विज्ञानसन्तानेनैव प्रवर्तते। तत्र विज्ञानसन्तानः यः वर्तते सः आत्मा। सः आत्मा इत्युच्यते। आत्मा इत्युच्यते। तत्र आत्मा विज्ञानसन्तानेनैव तथैव विज्ञानसन्तानादेव सर्वो लौकिकव्यवहारः प्रवर्तते इति तेषां स्थितिः। तत्र अभिधीयते समुदाये उभयहेतुकेऽपि तदप्राप्तिः। समुदाये उभयहेतुकेऽपि तद् अप्राप्तिः। संघातात् संघातोत्पत्तिः। समुदायः उभयहेतुकः वर्तते। कथम्? अणुहेतुकः पृथिव्यादिभूतात्मकः समुदायः। पृथिव्यादिहेतुकः शरीरेन्द्रियविषयरूपसमुदायः। अणवः पार्थिवसमुदायः, आप्यसमुदायः इति समुदायरूपेण भवन्ति। ततः शरीरेन्द्रियविषयरूपसङ्घातः भवति। समुदाये उभयहेतुकेऽपि तत्प्राप्तिः नोपपद्यते। तत्प्राप्तिः समुदायप्राप्तिः। जगदात्मक समुदाय उत्पत्तिः नोपपद्यते। तस्मिन् उभयहेतुकेऽपि समुदाये तत्प्राप्तिः नोपपद्यते। समुदायोत्पत्तिः तत्प्राप्तिः। तत्शब्दस्य समुदायः अर्थः, प्राप्तिशब्दस्य उत्पत्तिः इत्यर्थः। उभयहेतुकेऽपि समुदाये स्वीकृते समुदायोत्पत्तिः न सम्भवति इत्यर्थः। समुदाये समुदायोत्पत्तिः न सम्भवति इत्युक्तौ घटे घटोत्पत्तिः न सम्भवति इत्यर्थः। उभयहेतुके समुदाये स्वीकृते पक्षे स्वीकृते सति स्वीकृतेऽपि समुदायोत्पत्तिः उपपादयितुं न शक्यते एवाचयः। एवं भवता प्रक्रिया उच्यते चेदपि समुदायोत्पत्तिः उपपादयितुं न शक्यते। इदमेव अस्माभिः कण्ठस्थीकर्तव्यमस्ति। परमाणूनां पृथिव्यादिभूतानां च क्षणिकत्व अभ्युपगमात्। पृथिव्यादिभूतानां परमाणूनां क्षणिकत्वं स्वीकृतं। परमाणवः क्षणिकाः। परमाणुभ्यः पृथिव्यादिभूतानि जातानि, तान्यपि भूतानि क्षणिकानि। ज्ञातं वा? इदानीं पश्यन्तु। परमाणवः क्षणध्वंसिनः, भूतानि च क्षणध्वंसी। कदा संहतौ व्याप्रियन्ते समयः उच्यते। क्षणिकत्वं नाम प्रवृत्ति आवध्वंसविशिष्टत्वं। तत्र कदा संहतौ व्याप्रियन्ते, कदा वा संहन्यन्ते। संहत्यर्थं परमाणुषु प्रथमतः व्यापारः अपेक्षितः, अनन्तरं संहतिः वक्तव्या। कदा विज्ञानविषयभूताः
यते परमाणवः तत्र परमाणवः पृथिव्यादिभूतानि भवन्ति, परमाणवः पृथिव्यादिभूतानि भवन्ति, कदा च आन उपादानादि व्यवहार आस्पदतां भजन्ते, कदा वा आन उपादानादि व्यवहार आस्पदतां भजन्ते, आन उपादानादि व्यवहार आस्पदत्वं कदा भजन्ते? पश्यन्तु, चतस्रः दशा परमाणवः भवन्ति, परमाणवः संहतौ व्याप्रियन्ते इति एकादश, संहता भवन्ति इति द्वितीया दशा, अनन्तरं ज्ञानविषयीभूताः भवन्ति, पृथिवी आपः तेजसम् इति ज्ञानविषयत्वं भजन्ते, अनन्तरं आन उपादानादि व्यवहाराः भवन्ति किल, तेषां हानम् उपादानम्, एतादृश्यः चतस्रः अवस्थाः कथं वक्तुं शक्यन्ते भवतां पक्षे? यदा व्याप्रियन्ते, व्याप्रियमाणाः परमाणवः संहतिदशायां न सन्ति, तदेव उच्यते को वा विज्ञानात्मा, कः विज्ञानात्मा भवति, कञ्चविषयं स्पृशति, कञ्चविषय तत्र को वा विज्ञानात्मा कञ्चविषयं स्पृशति, कञ्चविषयं स्पृशति नाम कञ्चविषयम् इन्द्रियसम्बद्धं करोति, कश्च विज्ञानात्मा कमर्थं कदा वेदयते, विज्ञानात्मा कम् अर्थं कदा वेदयते, न कदाचित् वेदयते, कदा वेदयते इति पृष्ठ अभिप्रायः कदापि न वेदयते इत्यर्थः। तत्र मुक्तावल्याम् अस्ति एका पङ्क्तिः आरम्भे, ननु ईश्वरसद्भावे किं प्रमाणं, किं प्रमाणमिति पृष्टुः कः, भोः ईश्वरः अस्ति मया चिन्तितं, प्रमाणं वद इति तदर्थः, ईश्वरसद्भावे किं प्रमाणं, प्रमाणं नास्ति एव इत्यर्थः। पृष्टः बौद्धो वा चार्वाको वा किं प्रमाणमिति जिज्ञासया पृच्छति वा, नास्ति इत्येव, तद्वत् कदा वेदयते, कदापि न वेदयते। कं वा विदितमर्थं कश्च कदा उपादत्ते, विदितम् अर्थं, कः कश्चित् अर्थः विदितः, कः कदा उपादत्ते, कदा व्यापारे प्रवृत्तो भवति, स्पष्टः हि नष्टः, इन्द्रियसम्बन्धः यस्य जातः सः नष्टः, स्पृष्टः इन्द्रियसम्बद्धः पदार्थः इदानीं नास्ति, यः वेदितः सः नष्टः, विदितः नष्टः, कथञ्च अन्येन स्पृष्टम् अन्यः वेदयते, इन्द्रियसम्बन्धस्तावत् अन्यस्य जातः, अन्यः कथं वेदयते, इन्द्रियसम्बन्धः देवदत्तस्य जातः, यज्ञदत्तः वेदयते कथम्, अन्येन विदितमर्थम् अन्यः कथम् उपादत्ते, सन्तानानाम् एकत्वेपि सन्तानेभ्यः तेषां वस्तुतः वस्त्वन्तरत्व आरभ्योगमात् न तन्निबन्धनं व्यवहारादिकम् उपपद्यते भवति, तथा नास्ति भोः, एते सर्वे क्षणिकः भवन्तु, परन्तु सन्तानः एकः, सन्तानस्तावत् क्षणद्वयं क्षणत्रयं क्षणचतुष्टयं तिष्ठति, विज्ञानात्मा एकः सन्तानः, तत्र इन्द्रियद्वारा सम्बद्धः पदार्थः एकः सन्तानः इति चेत् तत्र वदति भोः सन्तानिनः क्षणिकाः, सन्तानस्तु स्थिरः इति कथं वक्तुं शक्यं, सन्तानिभ्यः अन्यः सन्तानः नास्ति, ज्ञातं वा, सन्तानः नाम सन्ततिः, सन्ततिरेकः, सन्ततो असङ्गताः परमाणुरूपाः पदार्थाः भवन्तु क्षणिकाः, ते नष्टाः,
एकां सन्ततिं स्थिराम् आदाय पूर्वं दृष्टा सा सन्ततिः सैव सन्ततिः इदानीं स्पृश्यते, इदानीं तावत् व्यवह्रियते इति वक्तुं शक्यते इति प्रश्नः। ज्ञातुं वा? सन्तानानाम् एकत्वेपि सन्तानेभ्यः तेषां वस्तुतः वस्त्वन्तरत्व आरभ्यभगमात् न तन्निबन्धनं व्यवहारादिकम् उपपद्यते। अहमर्थ एव आत्मा स च ज्ञातैव इति च उपवादितं पुरस्तात्। सर्वं भवद्भिः एवं रीत्या चिन्तनीयम्। आधुनिकरीत्या एका पट्टिका तत्र स्थापनीया। पट्टिकायाः स्थापनं एवमुच्यते किल, टेबल् इति वदन्ति किल, तद्रीत्या स्थाप्यते चेत् तत्र विषयविभागः ज्ञायते। प्रथमतः संहतिः कदा, अनन्तरं संहत्यर्थं व्यापारः कदा, संहतिः कदा, अनन्तरं ज्ञानविषयत्वं कथम्, आनोपादानादि व्यवहारविषयत्वं कदा, अनन्तरं विज्ञानात्मा कश्चित् इन्द्रियसम्बन्धः केन साकं, तदनन्तरं ज्ञानं केन साकं, केन साकं विषयकं ज्ञानं कथं तत्र व्यवहारः इत्यादिकं तत्र विचारणीयम्। अहमर्थे एव आत्मा स च ज्ञातैव इति च उपवादितं पुरस्तात्। इतरेतर प्रत्ययत्वाद् उपपन्नमिति चेत् न संघातभाव अनिमित्तत्वात्। तत्र वदति इतरेतर प्रत्ययत्वाद् उपपन्नमिति चेत् न संघातभाव अनिमित्तत्वात् इति। तत्र वदति तेषां पक्षे अविद्यादयः केचित् पारिभाषिकपदार्थाः स्वीकृताः, तेषाम् इतरेतरप्रत्ययत्वम्, इतरेतरहेतुकत्वं। प्रत्ययो नाम हेतुः, प्रतीयते अस्मादिति प्रत्ययः। इतरेतरप्रत्ययत्वात् परस्परं हेतुहेतुभावः वर्तते, अतः एतत् सर्वम् उपपन्नम् चेत् न संघातभाव। प्रत्ययशब्दः हेतुवाची इति श्रुतप्रकाशिकायां वर्तते। न संघातभाव अनिमित्तत्वात् आदिशब्देन विज्ञानविषयत्वं व्यवहारात्मकत्वं च विवक्षितम्। संघातभावं प्रति एतेषाम् अविद्यादीनां हेतुत्वं विवृणोति। अविद्यादीनाम् इतरेतरहेतुत्वेन उपपन्नं संघातभावादिकम् इति चेत् भगवान् तत्र विवृणोति तेषां मतम्। अविद्यादीनाम् इतरेतरहेतुकत्वं वर्तते इति कृत्वा संघातभावः भवति इति कथयितुः अभिप्रायः किं क्षणिकत्वं तेन त्यक्तं वा? इदानीं कथं विज्ञानविषयत्वं, कथं व्यवहारात्मकत्वं, कथं तत्र समुदायभावः इति किल पृष्टं। तस्य प्रधानप्रश्नः संहति, ज्ञानविषयत्वं, व्यवहारविषयत्वं। त्रिषु अंशेषु कथम् उपपत्तिः भवतां मते क्रियते? तत्र वदति एते सर्वे पदार्थाः क्षणिकाः, परन्तु अविद्यया एतत् सर्वम् उपपद्यते। श्लोकवाक्ये सर्वम् उक्तमस्ति। अविद्या हि नाम विपरीतबुद्धिः, अविद्या नाम का विपरीतबुद्धिः। क्षणिकादिषु स्थिरत्वादिगोचरतया संस्काराख्याः रागद्वेषादयः जायन्ते। तया संस्काराख्याः रागद्वेषादयः जायन्ते। रागः द्वेषः इत्यादिकं संस्कारशब्देन उच्यते। ततः चित्त अभिज्वलनरूपं विज्ञानं जायते।
ततः नामाख्याः चित्तचैत्ताः जायन्ते। ततः पृथिव्यादिकं रूपिद्रव्यं जायते। पृथिव्यादिकं रूपिद्रव्यं जायते। ततः अनन्तरं षडायतनाख्यम् इन्द्रियषट्कम्, आयतनशब्देन इन्द्रियाणि उच्यन्ते, षडायतनाख्यम् इन्द्रियषट्कं जायते। ततः स्पर्शाख्यः कायो जायते। ततः वेदनादयः जायन्ते। ततश्च पुनः अपि अविद्यादयः इति अविद्यादिका अन्योन्यमूला चक्रपरिवृत्ति। प्रथमतः अविद्यायाम् आरम्भः कृतः, अविद्यातः संस्कारः रागद्वेषादयः, चित्त अभिज्वलनम्, चित्त अभिज्वलनेन नामाख्याः चित्तचैत्ताः, पृथिव्यादिकं रूपद्रव्यं, षडायतनम् इन्द्रियं, स्पर्शाख्यः कायः, वेदनादयः, पुनः अविद्या। एवं चक्र अन्योन्यमूलतत्त्वं वर्तते, चक्रं वर्तते। एतच्च सर्वं पृथिव्यादिभूतभौतिकसङ्घातमन्त्रेण नोपद्यते। पश्यतु, अविद्यामारभ्य अविद्यायां समापितम्। अविद्यातः संस्कारः, संस्कारतः चित्ताभिज्वलनं, चित्ताभिज्वलनानन्तरं नामाख्याः चित्तचैत्ता, ततः पृथिव्यादिकम् इत्युक्तम्। पृथिव्यादिकं रूपद्रव्यम् इत्युक्तं किल। पृथिव्यादिकं तावत् अविद्यादिकं विना न भवति किल। तथा च एवम् उच्यते, पृथिव्यादिभूतभौतिकसङ्घातं सङ्घाता इति न भवति, तदनन्तरम् इन्द्रियषट्कं, स्पर्शाख्यः कायः, तदनन्तरं वेदनाः, वेदनादयः, तदनन्तरं पुनः अविद्या। अस्मिन् चक्रे यदि मध्ये पृथिव्यादिरूपद्रव्यं यदि न स्वीक्रियते तर्हि इदं चक्रमे उपपादयितुं न शक्यते। अतः सङ्घातभावादिकम् उपपन्नम् इति ज्ञातं वा। सङ्घातभाव अनिमित्तत्वादि खण्डनं क्रियते। तत्र अविद्यादीनां भूतभौतिकसङ्घातभावं प्रति निमित्तत्वं कथम्? वदन्ति अस्थिरेषु स्थिरत्वबुद्ध्यात्मिका अविद्या, तन्निमित्ताः रागद्वेषादयः अर्थान्तरस्य क्षणिकस्य संहति हेतुतां प्रतिपद्यन्ते। पश्यन्तु, क्षणिकादिषु स्थिरत्वादि, क्षणिके स्थिरत्वबुद्धिः, विपरीतबुद्धिः अविद्या। अविद्यया संस्काराः जायन्ते, संस्कारेण चित्ताभिज्वलनं चित्तचैत्ताः जायन्ते। तथा पृथिव्यादिरूपद्रव्यं जायते इति उच्यते। पृथिव्यादिरूपद्रव्यम् इत्यस्य कोऽर्थः? सङ्घातभावः इति किल अर्थः। तत्र अन्यत्र वर्तमानः भ्रमः कथम् अन्यस्य संहतिं प्रति कारणं स्यात्? शुक्तिकायां रजतबुद्धिः जायते इति मन्यता। शुक्तिकायां रजतबुद्धिः शुक्तिकादि अर्थसंहतिं प्रति हेतुर्भवति वा? शुक्तिकायां रजतबुद्धिर्जाता इति कृत्वा शुक्तिकायां संहतिं भवति वा तेन? तदेव वदति, यस्य क्षणिके स्थिरत्वबुद्धिः सः पुरुषः तदानीमेव नष्टः। कस्य रागादयः जायन्ते, कस्य चित्ताभिज्वलनं जायते। संस्काराश्रयं स्थिरमेकं द्रव्यम् आरभ्योपगच्छताम्, संस्कार अनुवृत्तिरपि न शक्या वक्तुं। संस्काराश्रयः स्थिरः आत्मा यदि न कल्प्यते, संस्कारस्य अनुवृत्तिरपि वक्तुं न शक्यते। प्रक्रियायामपि प्रथमतः किं उक्तं, रागद्वेषादयः उत्पद्यन्ते इति उक्तं किल। ततः परमेव ज्ञानसङ्गाणस्य अभिज्वलनम् इत्युक्तं। तदेव कथं सम्यक्? प्रथमतः रागद्वेषो नाम किं? ज्ञानविशेषः एव। रागद्वेषादयः संस्कारः। इदं पश्यन्तु, संस्कारशब्दस्य भवता एकस्य अर्थः स्वीकृतस्य सः अर्थः मास्तु। सर्वेपि पारिभाषिकाः पदार्थाः। रागद्वेषादयः भवन्ति चेत्
चित्त अभिज्वलनं भवति। लोके ज्ञानं कस्य भवति? रागद्वेषादिकस्य तस्य ज्ञानं भवति। ज्ञानशब्देन किं तत्त्वज्ञानं तत्र इति उच्यते वा? नास्ति। बौद्धमते ज्ञानम् अस्ति चेत् मोक्षः नास्ति। ज्ञानशब्देन एतादृशज्ञानं खलु उच्यते, विकल्पात्मकज्ञानं खलु उच्यते। तद्वेषाम् अनिष्टं किल विकल्पः एव। विकल्पात्मकज्ञानं खलु तद् ज्ञानशब्देन उच्यते। तद् रागद्वेषादिना किल भवति। मम रागद्वेषादि भवति, अत एव अहं भवान् सः स च परस्परं भिन्नाः इति पश्यामि। इति मम रागद्वेषादि किमपि नास्ति। मम भवत्सु वर्तमानः स्वरूपभेदोऽपि न ज्ञायते, सर्वम् एकरूपं ज्ञायेत। तेषां मतम्। उत्तरोत्पादे च पूर्वनिरोधात् इतश्च क्षणिकत्वपक्षे जगदुत्पत्तिः नोत्पद्यते। क्षणिकत्वपक्षे जगदुत्पत्तिः नोत्पद्यते इति इतश्च नाम एतद्धेतुनापि अस्माद्धेतोरपि न भवति। उत्तरक्षणोत्पत्तिवेलायां पूर्वक्षणः विनष्टः। भवान् पश्यतु, बौद्धमते क्षणिकः सर्वो हि पदार्थः इति उच्यते। वस्तुतः क्षणः इत्येव वक्तव्यम्। क्षण्यते, हिंस्यते इति व्युत्पत्त्या क्षणशब्दः द्रव्यपरः, वस्तुपरः। तेषां पक्षे धर्मधर्मीभावः नास्ति। क्षण्यते हिंस्यते इति व्युत्पत्त्या नाशप्रतियोगित्यर्थः लभ्यते। बौद्धमतमिदम् अस्ति, यद्वस्तु उत्पद्यते उत्पत्तेः हेतुः अन्वेष्टव्यः, नाशस्य हेतुः नान्वेष्टव्यः। नाशस्तु स्वरूपानुगतः। वस्तु उत्पन्नं चेत् नश्यत्येव अनन्तरक्षणे। नाशस्तु स्वरूपानुबन्धी वर्तते। अतएव अहेतुक विनाशः इत्येतत् उच्यते। उत्पत्तेस्तु हेतुः अन्वेष्टव्यः, नाशस्य हेतुः नान्वेष्टव्यः इति बौद्धमतम्। एतत् सर्वं मनसि स्थापनीयम्। उत्तरक्षण उत्पत्तिवेलायां पूर्वक्षणः विनष्टः। तस्य उत्तरक्षणं प्रति हेतुत्वं न भवति। प्रथमक्षणः अनन्तरक्षण उत्पत्तिवेलायां प्रथमक्षणः नष्टः। अनन्तरक्षण उत्पत्तिवेलायाम् अविद्यमानः अयं पूर्वक्षणः कथं तं प्रति हेतुस्य? भवता प्रष्टुं शक्यते, भो कार्यनिहितं पूर्ववर्तित्वं किल इष्टं, कार्यसमकालवर्तित्वं नेष्टं किल इत्येतत् समकालवर्तित्वम् इष्टमिति कृत्वा अभावस्य हेतुत्वे, अभावः हेतुश्चेत् सर्वं प्रति हेतुः स्यात्। अभावः किल हेतुः, अभावस्य हेतुः सर्वत्र अभावः वर्तते किल। तत्र वदति, भोः पूर्वक्षणवृत्तित्वे हेतुत्वमिति मया उच्यते। पूर्वक्षणवृत्तित्वे हेतुत्वं मया उच्यते चेत् तर्हि कश्चित् घटक्षणः अत्र अस्ति। इदानीं कश्चित् घटक्षणः वर्तते। अनन्तरक्षणे तदुत्तरक्षणभाविनः सर्वे पदार्थाः, गोमेषादयः सर्वेपि एतद् पूर्वघटक्षणः वर्तते किल, तद्धेतुः स्यात्। पूर्वक्षणवृत्तित्वम् अनन्तरक्षणोत्पन्नघटपटादीनां सर्वेषां कृते पूर्वक्षणवृत्तित्वं तस्य घटस्य अस्ति किल। गोमहिष अश्वकूड्य पाषाणादीनां त्रैलोक्यवर्तिनां हेतुः स्यात्। अथ एकजातीयस्यैव पूर्वक्षणवर्तिना हेतुत्वं विष्यते। तत्र वदति तथा नास्ति। अयं घटक्षणः अनन्तरघटक्षणं प्रति कारणम्। अयं पटक्षणः अनन्तरपटक्षणं प्रति कारणम्। परन्तु अयं पटक्षणः अनन्तरघटक्षणं प्रति कारणं भवतु इति प्रष्टुं न शक्यते। जातिभेदः वर्तते इति चेत् पुनः प्रश्नः,
अनन्तरक्षणे ये ये पटक्षणाः सन्ति लोके तेषां सर्वेषां पटक्षणानाम् एतद्देशवर्ती पटक्षणः कारणं स्यात्। तदपि ओम् इति अङ्गीकर्तुं न शक्यते। तदनन्तरम् एवम् उच्यते तेन, तथा नास्ति भोः, एकः घटक्षणः तदनन्तरक्षणे एकघटक्षणे प्रति कारणम्, तज्जातीयानां सर्वेषां प्रति कारणं न चेत् कस्य एकस्य कः एकः हेतुरिति विवेचनं क्रियताम्। तदपि अथ यस्मिन् देशे यः घटक्षणः स्थितः तद्देशसम्बन्धिने उत्तरघटक्षणस्य सः हेतुः। एवम् उच्यते, यस्मिन् देशे यः घटक्षणः स्थितः, यः घटक्षणः स्थितः तद्देशसम्बन्धिनः उत्तरघटक्षणस्य सः हेतुः। ज्ञायते किल? यस्य उत्तरक्षणस्य उत्तरघटक्षणस्य कः पूर्वघटक्षणः हेतुः इति नियामकं नास्ति इत्युक्तं। देशः नियामकः इति चेत् तर्हि देशः स्थिरो वा? पूर्वस्मिन् क्षणे अयमेव देशः आसीत्, इदानीमपि क्षणे सः देशः वर्तते, कथं वक्तुं शक्यते? किञ्च चक्षुरादिसम्प्रयुक्तः यः अर्थः सः ज्ञानोत्पत्तिकाले नास्ति। अर्थस्य ज्ञानविषयत्वं न सम्भवति। इदं पुस्तकमस्ति, चक्षुसम्प्रयोगः अस्मिन् पुस्तके भवति। चक्षुसम्प्रयोगः चक्षुसन्निकर्षः पुस्तके भवति। यथा ज्ञानं भवति तस्मिन् समये इदं पुस्तकं नास्ति क्षणिकत्वात्, तर्हि ज्ञानविषयत्वं कथं वक्तुं शक्यते? यतः यत्र इन्द्रियसम्प्रयोगो जातः समष्टः, तर्हि तस्य ज्ञानविषयत्वं कथं वक्तुं शक्यते? इतः परं वदति असति प्रतिज्ञोपरोधः यौगपद्यम् अन्यथा इति। असत्यपि हेतौ कार्यं जायते इति उच्यते, तर्हि सर्वं सर्वत्र सर्वदा उत्पद्येत इत्युक्तम्। असत्यपि हेतौ कार्यम् उत्पद्यते इति उच्यते, तर्हि सर्वं सर्वत्र सर्वदा उत्पद्येत। ज्ञातं वा? सर्वं सर्वत्र सर्वदा उत्पद्येत इत्युक्तं। पूर्वमुक्तं किल? असत्यपि नाम पूर्वक्षणे वर्तमानः इदानीं क्षणे नास्ति चेदपि कार्यं भवति चेत् अभावस्य हेतुत्वे सर्वं सर्वत्र सर्वदा उत्पद्येत। अभावस्य हेतुत्वे नाम अभावस्य स्वसमानकालवर्तित्वेन हेतुत्वे, अभावस्य स्वसमानकालवर्तित्वेन हेतुत्वे सर्वं सर्वदा सर्वत्र उत्पद्येत इति। न केवलम् उत्पत्तिविरोध एव प्रतिज्ञा च भवता उपरुध्येत। उत्पत्तिविरोधे एव न केवलं प्रतिज्ञा च भवता उपरुध्येत। का प्रतिज्ञा भवताम्? अधिपति सहकारी आलम्बन समनन्तरप्रत्ययाः चत्वारः ज्ञानोत्पत्तिहेतवः इति। तत्र अधिपतिः इन्द्रियं, सहकारी नाम आलोकारी, आलम्बनं नाम विषयः। अधिपति सहकारी आलम्बन, समनन्तरप्रत्ययः नाम अव्यवहित प्रत्ययः, अव्यवहित पूर्वप्रत्ययः। अनन्तरशब्दः पूर्वस्मिन्नपि प्रयुज्यते, उत्तरस्मिन्नपि प्रयुज्यते। अत्र समनन्तरप्रत्ययः इत्यनेन अव्यवहितपूर्वं यः प्रत्ययः एतत् सर्वं विज्ञानोत्पत्तौ हेतवः इत्युक्तम्। तत्र किं भवति? एतेषां विज्ञानोत्पत्तिहेतुत्वं भवता उक्तं, परन्तु असत्यपि हेतौ कार्यं भवति चेत् सर्वं सर्वत्र सर्वदा उत्पद्येत, सर्वं सर्वत्र उत्पद्येत इति दोषः भवति किल? तर्हि भवतां प्रतिज्ञा कुत्र गच्छति? प्रतिज्ञायाः हानिः भवति। अधिपत्यादीनां कारणत्वं कथं भवता वक्तुं शक्यते? अधिपतिः पूर्वक्षणे वर्तते, अनन्तरक्षणे अधिपतिर्नास्ति किल?
तर्हि अधिपतेः अभावे अपि तत्समानकालं कार्यं जायते इति स्वीक्रियते। अभावस्य कारणत्वे सति सर्वं सर्वदा सर्वत्र उत्पद्येत इति प्रश्नः तिष्ठति। प्रतिज्ञा अनुपरोधाय एवं वक्तव्यं, घटक्षणे स्थितेव घटक्षणान्तरं जायते इति उच्यते। तर्हि योगपद्यं स्यात्, कार्यकारणयोः घटक्षणयोः योगपद्यं स्यात्। योगपद्यं स्यात् नाम योगपद्येन उपलब्धिः स्यात् इत्यर्थः। पश्यतु, घटक्षणः अनन्तरक्षणे अन्यः घटक्षणः जायते इत्युक्तौ तस्मिन् काले पूर्वघटक्षणः नास्ति। तस्य अभावे तत्समकालं घटक्षणः यदि जायेत तर्हि अभावस्य घटक्षणं प्रति कारणत्वं स्वीक्रियेत। तर्हि अभावस्य घटक्षणं प्रति कारणत्वं स्वीक्रियेत। तर्हि सर्वं सर्वदा सर्वत्र उत्पद्येत इति प्रश्नः स्यात्। तद्वारणार्थं घटक्षणे स्थिते एव तस्मिन्नेव क्षणे घटक्षणान्तरं जायते इत्युक्तौ। तर्हि योगपद्येन कार्यकारणयोः द्वयोरपि उपलब्धिः प्रसज्यते। तथा नास्ति किल, घटद्वयं तत्र ज्ञायते वा? नास्ति। न च तथा उपलभ्येत, न च तथा उपलभ्येत। क्षणिकत्व अन्यथा इत्यत्र अन्यथा योगपद्येन उपलब्धिः प्रसज्यते, परन्तु तथा उपलब्धिर्नास्ति। तर्हि क्षणिकत्व प्रतिज्ञा च हि एवं गीयते। क्षणिकत्वं स्थितमेव इति चेत् तर्हि इन्द्रियसम्प्रयोगज्ञानयोः योगपद्यं प्रसज्येत। क्षणिकत्वमपि भवतां नास्ति। प्रथमतः इन्द्रियसम्प्रयोगः, अनन्तरम् इन्द्रियसम्प्रयोगः यस्मिन् घटे सः घटः अनन्तरक्षणे अस्ति इति चेत् तर्हि क्षणिकत्वभङ्गः घटस्य। तर्हि क्षणिकत्वं स्वीक्रियते इति चेत् तर्हि इन्द्रियसम्प्रयोगः यस्मिन् काले तस्मिन्नेव काले ज्ञानमपि स्वीकर्तव्यः स्यात्। इन्द्रियसम्प्रयोगज्ञानयोः योगपद्यं प्रसज्येत। सूत्रार्थः एवं वक्तव्यः, अन्यथा योगपद्येन उपलब्धिः स्यात्। प्रतिसंख्या निरोधा प्राप्तिः अविच्छेदात् उच्यते। प्रतिसंख्या निरोधा प्राप्तिः अविच्छेदात् इति सूत्रम्। एवं तावत् असतः उत्पत्तिः निरस्ता। एतावत्पर्यन्तम् असतः उत्पत्तिः निरस्ता। सतः निरन्वयविनाशोऽपि नोपपद्यते इत्युच्यते। सतः निरन्वयविनाशोऽपि नोपपद्यते इति इतः परम् उच्यते। अयमाशयः तत्र क्षणिकत्ववादिनः एवं स्वीकुर्वन्ति। मुद्गराभिघातानन्तरम् उपलब्धियोग्यः सदृशसन्तान अवसानरूपः। सदृशसन्ताने अवसानं यस्य सः स्थूलः उपलब्धियोग्यः कश्चित् सन्तानः। अन्यः सदृशः एव सन्तानः, मुद्गरपातादिकं नास्ति। उपलब्धि अनर्हः प्रतिक्षणभावी कश्चित् सूक्ष्मः विनाशः वर्तते। तस्य निरन्वयविनाश यः निरन्वयो विनाशः प्रतिसंख्यानिरोध अप्रतिसंख्यानिरोधशब्दाभ्याम् अभिधीयेते। प्रतिसंख्या इति स्यात्। प्रतिसंख्यानिरोध अप्रतिसंख्यानिरोध शब्दाभ्याम् अभिधीयेते। तौ न संभवतः इत्यर्थः। अयम् आशयः सदृशसन्ताने पूर्वक्षणभावी च उपलब्धि अनर्हः सूक्ष्मश्च यः निरन्वयविनाशः उभयत्रापि निरन्वयविनाशः। परन्तु कुत्रचित् सदृशसन्तानपर्यवसानं, कुत्रचित्
सदृशसन्तान अवसानरूपः वर्तते। मुद्गर अभिघातः यदा भवति तदानीं सदृशसन्तानस्य अवसानं, मया सदृशसन्ताने अवसानं यस्य इत्युक्तं, सदृशसन्तानस्य अवसानं, सदृशसन्तानस्य अवसानं भवति, समाप्तिः भवति। मुद्गराभिघातानन्तरं कश्चित् विनाशः उपलब्धियोग्यः वर्तते, सः स्थूलः। प्रतिक्षणं तत्र सदृशसन्तानरूपः कश्चित् निरन्वय, सदृशसन्ताने प्रतिक्षणभावी निरन्वयः विनाशः कश्चित् अस्ति। उभयत्रापि निरन्वय विनाशः अवसानम् इति वदति। अत्रापि उभयत्रापि निरन्वय विनाशः, उभयत्रापि निरन्वय विनाशः एव। सान्वय विनाशः कुत्रापि नास्ति। तथा नास्ति। उत्तरत्रापि उभयत्रापि निरन्वय विनाशः। कुत्रचित् अयं विनाशः उपलब्धि अर्हः भवति, घटो नष्टः इति वदति। अन्यथा तु निरन्वय विनाशे सत्यपि उपलब्धि अनर्हत्वं वर्तते, सा अप्रतिसंख्यानिरोधः। प्रतिसंख्या अप्रतिसंख्या इति पदयोः विग्रहः नाशप्रतीपा संख्या प्रतिसंख्या तया निरोधः, प्रतिसंख्या निरोधः। संतम् असंतं करोमि इत्येवं रूपता एवं बुद्धे प्रतीपत्वम्। यद्वा संख्या विषयः तस्य प्रतिकूला असत्त्वग्राहिणी लौकिकानां बुद्धिः। नाश प्रतीपा संख्या, संख्यानां बुद्धिः तया निरोधः। संतमेव असन्तं करोमि इति बुद्ध्या, संतम् इमं घटम् असन्तं करोमि इति या बुद्धिर्भवति सा नाशप्रतीपा, नाशविरोधिनी संख्या, सा प्रतिसंख्या। तया निरोधः जायते मुद्राभिघातास्थले। कुतः? अविच्छेदात्। सतः निरन्वय विच्छेद असंभवात्। सतः निरन्वय विच्छेदः कथं भवितुमर्हति? अस्माभिः श्रीविष्णुपुराणरीत्या सर्वं पूर्वमेव उक्तं वर्तते। अविच्छेदात् सतः निरन्वय विच्छेद असंभवात्। असंभवश्च सतः उत्पत्तिविनाशो नाम अवस्थान्तरापत्तिरेव। कुतः असंभवात्? निरन्वय विनाशः कुतः न सम्भवति? सतः उत्पत्तिविनाशो नाम अवस्थान्तरापत्तिरेव। उत्पत्तिः नाशश्च अवस्थान्तरापत्तिरेव सत्पदार्थस्य। असत्कार्यवादिनः वयं न भवामः तदानीमपि वस्तु सदैव अवस्थायोगिद्रव्यम् एकमेव स्थिरमिति कारणादन्यत्वं कारणस्य उपादयति। अस्माभिः तदन्यत्वम् इत्यत्र प्रतिपादितः, ज्ञातं वा? एवञ्च निरन्वयविनाशः इति अन्वयरहितः विनाशः कदापि न भवितुमर्हति। तत्र वदति निर्वाणस्य दीपस्य निरन्वयविनाशदर्शनमस्ति किल। दीपः वर्तते, सः दीपः तत्र भवति निर्वाणदशायामस्ति, तदानीं तु निरन्वयविनाशः वर्तते। एवं तद्वत् सर्वत्रापि निरन्वयविनाशः भवितुमर्हति किल इति चेत्, भोः घटशरावादौ सदैव अवस्थान्तरापत्तिः विनाशः इति ज्ञातम्। यतः घटो विनष्टः इति स्थलेपि मृदः अनुवृत्तिः दृश्यते, मृदः द्रव्यस्य अनुवृत्तिः दृश्यते। अतः द्रव्यस्य अवस्थान्तरापत्तिरेव विनाशः इति निर्णीते सति प्रतिपादावपि निर्वाणदशायां सूक्ष्मतया अनुवृत्तिः स्वीकर्तव्या। द्रव्यस्य तेजसः अनुवृत्तिः स्वीकर्तव्या। तत्रापि अवस्थान्तरापत्तिकल्पनस्य युक्तत्वात्
सर्वत्र सदैव अवस्थान्तरावृत्तिः नाशः इति स्वीक्रियते चेत् निर्वाणदशायां प्रदीपस्य अवस्थान्तरावृत्तिरेव नाशः इति स्वीक्रियताम्। किमर्थं निर्णयविनाशः तत्र स्वीक्रियते इति। प्रदीपादौ सूक्ष्मदशापत्यापि अनुपलम्भो वर्तेः। तर्हि प्रदीपादौ निरन्वयविनाशः नास्ति इत्युक्तौ उपलभ्यताम्। सूक्ष्मदशापत्या नोपलभ्यते। यथा घटशरावादिकं नष्टं चेदपि मृदः उपलब्धिः वर्तते अनन्तर अवस्थायामपि तद्वत् तत्र द्रव्यस्य अनुवर्तमानत्वे उपलब्धिः स्यात् चेत् सूक्ष्मत्वात् नोपलभ्यते। उभयथा च दोषात् क्षणिकत्ववादिनः तुच्छात् उत्पत्तिं स्वीकुर्वन्ति। उत्पन्नस्य तुच्छतापत्तिं च तत्र पुनः वदामि। क्षणिकत्ववादिनः तुच्छात् उत्पत्तिं स्वीकुर्वन्ति, उत्पन्नस्य तुच्छत्वं स्वीकुर्वन्ति। उभयमपि न सम्भवति एतावता उक्तम्। तुच्छात् नाम अभावात्, अभावात् उत्पत्तिः न सम्भवति इत्युक्तम्। उत्पन्नः अनन्तरक्षणे एव अभावप्रतियोगी भवति। उत्पन्नस्य तुच्छत्वापत्तिः इति उभयमपि न सम्भवति इत्युक्ते क्षणिकत्वं नास्ति तस्य अयमेव अर्थः। तुच्छात् उत्पत्तौ उत्पन्नस्य तुच्छत्वापत्तौ च दोषोऽपि भवति। कः इदं ज्ञायते वा मया उच्यमानं? ज्ञायते वा न वा? अभावात् उत्पत्तिः, उत्पन्नः अभावात्मकः भवति इत्युक्तौ दोषः उच्यते। यदि अभावात् जगदुत्पत्ति तर्हि अभावरूपः भवेत्। यत् यस्मात् उत्पद्यते तदात्मकं दृष्टम्। मृदः उत्पन्नः घटः मृदात्मकः, सुवर्णात् उत्पन्नः घटः सुवर्णात्मकः भवति। सुवर्णघटः मकुटम् इति उक्तमस्ति। तत्र जगत् तुच्छात्मकं भवतापि नोच्यते। जगत् सत् इत्युच्यते त्वया। यत् सत् तत् क्षणिकमिति किल तेषां व्याप्तिः। जगतः सत्त्वं त्वयापि उच्यते। मया किम् आपाद्यते? अभावात् उत्पद्यते चेत् इदमपि अभावरूपं भवति। अस्य अभावरूपत्व अनन्तरं भवति चेत् तदपि ततः निरन्वये विनाशे न च प्रतीयते। जगत् तुच्छात्मकं त्वयापि नाङ्गीक्रियते, नापि प्रतीयते, न उपलभ्यते। सतः निरन्वये विनाशे, सतः तुच्छतापत्तिः यदि स्वीक्रियते तर्हि एकक्षणादूर्ध्वं जगत् तुच्छं स्यात्। इदं जगत् अस्मिन् क्षणे वर्तते, अनन्तरक्षणे तुच्छं स्यात्। पश्चात् तुच्छात् जगदुत्पत्तौ अनन्तरोक्तं तुच्छात्मकत्वमेव स्यात्। पङ्क्तिः एवं स्यात्, तथा नास्ति। इदं जगत् एतत् क्षणात्मकं वर्तते, यद् अनन्तरक्षणे इदं जगत् नास्ति, इष्यते। परन्तु तदानीं तुच्छमस्ति किल, तुच्छम् इत्युच्यते किल। ततः जगदुत्पद्यते, तत् समानक्षणे जगदुत्पद्यते। समानक्षणे जगदुत्पद्यते चेत् पश्चात् तुच्छात् जगदुत्पत्तौ
अनन्तरोक्तं तुच्छात्मकमेव स्यात् तुच्छात्मकत्वमेव इति तुच्छात्मकत्वमेव इति अनन्तरोक्तं तुच्छात्मकमेव स्यात् अत्र तुच्छात्मकत्वमेव इति पङ्क्तिरस्ति पश्चात् तुच्छात् जगदुत्पत्तौ अनन्तरोक्तम् एवम् अनन्तरोक्तम् इदानीमेव उक्तं किल तादृश तुच्छात्मकत्वं स्यात् अनन्तरोक्तं न अनन्तरपङ्क्तौ समनन्तरपङ्क्तौ यद् तुच्छात्मकत्वम् उक्तं तद् तुच्छात्मकत्वं स्यात् तस्य एक एव दोषः उक्तः न जगत् अनन्तरक्षणे जगत् सत् ततः अनन्तरक्षणे जगतः अभावः यदि स्वीक्रियते तर्हि उत्पन्नस्य तुच्छतापत्या अनन्तरक्षणे तुच्छमेव स्यात् सर्वम् इति प्रथमतः दोषः न तुच्छा जगदुत्पत्तिः यदि स्वीक्रियते तर्हि जगतः तुच्छत्वापत्तिः स्यात् जगतः तुच्छत्वापत्तिः स्यात् इति एकः दोषः नास्ति तत्र तुच्छात् तत्र किम् उक्तं तुच्छात् उत्पत्तिः स्वीक्रियते चेत् एको दोषः उत्पन्नस्य तुच्छतापत्तिः अपरो दोषः तुच्छात् जगदुत्पत्तिः स्वीक्रियते चेत् तुच्छत्वापत्तिः सत्यम् उत्पन्नस्य तुच्छत्वापत्तिः यदि स्वीक्रियते तर्हि एकक्षणानन्तरं जगतः तुच्छत्वापत्तिः स्यात् तत् तुच्छत्वं कथम् इति चेत् तुच्छात् उत्पन्नत्वादेव तस्य तुच्छत्वम् एवं तस्य तथा नास्ति तुच्छात् उत्पन्नस्य अनन्तरक्षणे अभावः स्वीक्रियते किल तर्हि इदानीं जगदस्ति अनन्तरक्षणे अभावश्चेत् तुच्छतापत्तिः स्यात् जगतः तुच्छतापत्तिः स्यात् अनन्तरक्षणे जगतः तुच्छतापत्तिः स्यात् न तुच्छतापत्तिर्नास्ति तस्मिन् क्षणे तुच्छमस्ति अभावः अस्ति किल तत्क्षणे एव जगत् अभावात् जायते इत्युक्तौ अभावात् जायमानस्य द्वितीयक्षण जगतः अपि अभावात्मकत्वं स्यात् इत्युच्यते अतः उभयथापि दोषात् न भवदुक्तप्रकारौ उत्पत्तिनिरोधो अतः भवदुक्तरीत्या उत्पत्तिः निरोधश्च अभावश्च न वक्तव्यो निरोधशब्दस्य नाशः इत्यर्थः आकाशे च अविशेषात् तत्र आकाशः न स्वीक्रियते इत्युक्तम् बाह्य आभ्यन्तरवस्तुनः स्थिरत्वप्रतिपादनाय प्रतिसंख्या निरोधयोः तुच्छरूपता निराकृता तत्र प्रतिसंख्या निरोधः इत्यस्य सर्वदा व्याख्यानं किं क्रियते प्रतिसंख्या नाम संख्याविशेषः प्रतिसंख्या संख्यां प्रति प्रतिसंख्या संख्याविषयीभूतः निरोधः ज्ञानविषयीभूतः विनाशः इति व्याख्यानं क्रियते सुलभतया परन्तु भावप्रकाशिकायाम् अन्यापि व्याख्या कृता वर्तते प्रतिपा संख्या नाम नाशप्रतिपा संख्या प्रतिसंख्या नाशप्रतिपा न सत्त्वप्रतिपा संख्या नाशः भवतु नश्यतु इति बुद्धिः नाशप्रतिपा नास्ति एतद्विपरीता बुद्धिः सन्तम् असन्तं कारयामि इति बुद्धिः सन्तम् असन्तं करोमि इति या बुद्धिः वर्तते सा तया संख्यया यो निरोधः तया बुद्ध्या यो नाशः सा प्रतिसंख्या निरोधः इति अत्र उक्तमस्ति तत्र प्रतिसंख्या निरोधयोः तुच्छरूपता निराकृता तत्प्रसंगेन ताभ्यां सह तुच्छत्वेन सौगतैः परिगणितस्य आकाशस्यापि तुच्छता प्रतिक्षिप्यते तत्प्रसंगेन ताभ्यां तुच्छत्वेन सौगतैः परिगणितस्य आकाशस्यापि तुच्छता प्रतिक्षिप्यते तत्प्रसंगेन ताभ्यां सह प्रतिसंख्या निरोधाभ्यां सह सौगतैः तुच्छत्वेन परिगणितः आकाशः आकाशस्यापि तुच्छता प्रतिक्षिप्यते आकाशात्
निरुपाख्यता न युक्ता आकाशे च अविशेषात् आकाशे च निरुपाख्यता न युक्ता आकाशे च निरुपाख्यता निरुपाख्यत्वं नाम अलीकत्वम् अनुपाख्यं निरुपाख्यं शब्दः तत्र वर्तते आकाशे च निरुपाख्यता न युक्ता कुतः तत्र यथा पृथिव्यादिकं भावरूपत्वेन अभ्युपगतं पृथिव्यादिकं तद्वत् आकाशमपि भावरूपत्वेन अभ्युपगम्यताम् कथम् अबाधितप्रतीति सिद्धत्वम् अस्ति इति कृत्वा आचार्यैः न्यायसिद्धान्तरे विधिरूपत्वादि प्रयोगः भावत्वेन प्रतीयमानत्वम् उभयत्रापि वर्तते पृथिव्यामपि अस्ति आकाशेऽपि अस्ति सा प्रतीतिः अबाधिता वर्तते पृथिव्यादिविषये आकाशेऽपि अबाधिता वर्तते तर्हि आकाशः कुतः न स्वीक्रियते अत्र शेनः पतति अत्र गृध्रः नाम कळ्ळु शेना नाम परन्दु इति शेनादिप्रथमदेशत्वेन आकाशः प्रतीयते तत्र वदति पृथिव्यादि अभावमात्रम् आकाशः इति ते वदन्ति तत्र प्रश्नः क्रियते विकल्पासनत्वात् कथम् अभावश्चतुर्विधः किल प्रागभावः प्रध्वंसाभावः अन्योन्याभावः अत्यन्ताभावश्च आकाशः पृथिव्यादि प्रागभावः इति वक्तुं न शक्यते कुतः प्रागभावः प्रध्वंसो वा इति आकाशः तर्हि पृथिव्यादिषु वर्तमानेषु आकाशप्रतीतिः न भविष्यति इति कृत्वा निराकाशं जगत् स्यात् पश्यतु पृथिव्याः ध्वंसः पृथिव्याः प्रागभावः आकाशः पृथिवीपक्षणं पृथिव्यादीनां प्रागभावः पृथिव्यादीनां ध्वंसः आकाशः इत्युक्तौ पृथिव्यादीनां सत्त्वे प्रागभावध्वंसयोः उत्पादनं कर्तुं न शक्यते इति कृत्वा जगत् निराकाशं स्यात् प्रतीति अस्ति इत्येव किल अनिष्ट आपादनं करणीयं सत्यं निराकाशं नाम आकाशः प्रतीयते किल योगः एव अनिष्टः इत्येव प्रतीति उपादनीया किल पृथिव्यादीनां ध्वंसप्रागभावो आकाशः इत्युक्तौ तेषां सत्त्वे आकाशप्रतीति कथम् उपपाद्यते किं विषयिणी सा प्रतीतिः स एव किं यतः प्रतीयते तदेव ध्वंसप्रागभावव्यतिरिक्तः इति निश्चीयते इत्येव वक्तव्यं सत्यं तर्हि ध्वंसप्रागभावो न आकाशः किल तत् इतरेतराभावः आकाशः नाम ध्वंसः अन्योन्याभावः आकाशः इत्युक्तौ इतरेतराभावः तत्तद्वस्तुगतः इति कृत्वा तेषाम् अन्तराळे आकाशप्रतीतं नास्ति घटभेदः पटे अस्ति पटभेदः घटे अस्ति मध्ये घटपटयोर्मध्ये आकाशप्रतीतिर्न स्यात् घटपटयोर्मध्ये आकाशप्रतीतिर्न स्यात् अत्यन्ताभावः स्वीक्रियताम् चेत् पृथिव्यादीनाम् अत्यन्ताभावः वक्तुं न शक्यते तस्य अभिप्रायः अत्यन्ताभावः नित्यः किल पृथिव्यादीनाम् अत्यन्ताभावः वक्तुं न शक्यते किञ्च अभावः अस्माकं मतरीत्या सूत्रप्रकाशिकायां सम्यक् वर्णनं कृतमस्ति कः अभावः किं रूपः इति अभावस्य विद्यमानपदार्थ अवस्थाविशेषत्व उपपादनाच्च आकाशस्य अभावरूपत्वेपि न निरुपाख्यत्वम् आकाशस्य अभावरूपत्वं स्वीक्रियते चेदपि निरुपाख्यत्वं नास्ति अभावः विद्यमानस्य वस्तुनः अवस्थाविशेषरूपः किञ्च
आकाशः अंडान्तर्वर्ती चेत् अंडान्तर्वर्ती भिन्नः आकाशः त्रिवृत्करणयुक्तः नास्ति। प्रथमतः आकाशः सृज्यते अनन्तरमेव त्रिवृत्करणं भवति। अंडान्तर्वर्ती आकाशः त्रिवृत्कृतः वर्तते। त्रिवृत्करण उपदेश प्रदर्शित पंचीकरणेन त्रिवृत्करण उपदेशः वर्तते छान्दोग्ये, तेन पंचीकरणं प्रदर्शितं वर्तते। तेन पंचीकरणेन रूपवत्वं वर्तते। अतः चाक्षुषत्वेऽपि अविरोधः। परन्तु आचार्यैः इदमुक्तमस्ति, अत्र निर्भरः नास्ति भाष्यकाराणां। त्रिवृत्करणेन आकाशस्य रूपवत्वं स्वीकृत्य रूपवत्वाद् आकाशः प्रत्यक्षः इति उपवादने भाष्यकारस्य तात्पर्यं नास्ति। अतः अपिशब्दः चाक्षुषत्वेऽपि अविरोधः इति। अत्र निर्भरः नास्ति। सिद्धान्तः कः? प्रतीतिबलात् आकाशश्चाक्षुषः, प्रतीतिबलात् आकाशश्चाक्षुषः। चाक्षुषत्वे रूपं प्रयोजकम् इति नास्ति। अनुस्मृतेश्च कुतः रूपरहितस्यापि रूपस्य प्रत्यक्षं दृश्यते। द्रव्यप्रत्यक्षरूपं कारणम् इत्युक्तौ तत्र एवमुच्यते, रूपवन्मिश्रितत्वं कारणम् इति उच्यते। रूपवन्मिश्रितत्वं कारणम् इति वदामः। सर्वत्र रूपं कारणमिति वक्तुं न शक्यते। अनुस्मृतेश्च पूर्वप्रस्तुतं वस्तुनः स्थिरत्वमेव उपपाद्यते इति। अनुस्मृतेश्च अनुस्मृति शब्दस्य प्रत्यभिज्ञा इत्यर्थः। पूर्वमपि स्मर्यमाणम् अनुमानस्य यत्र स्मर्यमाणम् इत्यत्र प्रत्यभिज्ञायमानम् इत्यर्थः उक्तः वैश्वानराधिकरणे। इति प्रत्यभिज्ञायमानम् इति अन्वयः। पूर्वप्रस्तुतं वस्तुतः स्थिरत्वमेव उपपाद्यते। पूर्वप्रस्तुतं वस्तुनः स्थिरत्वमेव उपपाद्यते। अनुस्मरणं पूर्वानुभूतवस्तुविषयं ज्ञानं प्रत्यभिज्ञानम् इत्यर्थः। अनुस्मरणं नाम पूर्वानुभूतवस्तुविषयकं ज्ञानं प्रत्यभिज्ञानम् इत्यर्थः। अनुस्मरणं पूर्वानुभूतवस्तुविषयं ज्ञानं प्रत्यभिज्ञानम् इत्यर्थः। तदेवेदमिति सर्वं वस्तुजातम् अतीतकाल अनुभूतं प्रत्यभिज्ञायते। तदेवेदम् इति स्थैर्यदृष्ट्योः न संदेहः इति श्लोकः वर्तते, जैनाचार्यः श्लोकः। स्थैर्यदृष्ट्योः न संदेहः। प्रत्यभिज्ञाम् आश्रित्यैव बौद्धमतखण्डनं वर्तते। प्रत्यभिज्ञैव प्रधानयुक्तिः। अत्र स्वयं बादरायणः वदति अनुस्मृतेश्च इति। तदेवेदमिति सर्वं वस्तुजातम् अतीतकाल अनुभूतं प्रत्यभिज्ञायते। अतीतकाल अनुभूतमेव सर्वं वस्तुजातं तदेव इदमिति प्रत्यभिज्ञायते। न च भवद्भिः ज्वालादिष्विव सादृश्यनिबन्धनोऽयम् एकत्वव्यामोह इति वक्तुं शक्यम्। तत्र उच्यते ज्वालादिषु सादृश्यनिबन्धनः अयम् एकत्वव्यामोहः। ज्वालादिषु सादृश्यनिबन्धनः एकत्वभ्रमः भवति किल, चयं दीपज्वाला इति। तद्वत् सादृश्यनिबन्धना इयं प्रत्यभिज्ञा इति भवद्भिः वक्तुं न शक्यते। यतः व्यामुख्यतः ज्ञातुः एकस्य अभावात्। कस्य व्यामोहः? मुख्यं जनः कः? व्यामुख्यतः ज्ञातुः एकस्य अनभ्युपगमात्। न हि अन्यानुभूतेन एकत्वं सादृश्यं वा स्वानुभूतस्य अन्यानुसन्धत्ते। अन्यानुभूतेन एकत्वं सादृश्यं वा स्वानुभूतस्य अन्यानुसन्धत्ते। अन्यानुभूतेन एकत्वं भवता अनुभूतं किञ्चित् वस्तु, तेन एकत्वं, तेन सादृश्यं, तेन वस्तुना सादृश्यं स्वानुभूतस्य अन्यः कथम् अनुसन्धातुं शक्नोति? अतः भिन्नकालवस्त्वाश्रय सादृश्यानुभवनिबन्धनम् एकत्वव्यामोहं वदद्भिः ज्ञातुरेकत्वम् अवश्यम् आश्रयणीयम्। भिन्नकालवस्तु, कालभेदेन एकं वस्तु वर्तते,
तद्गतं सादृश्यं प्रथमतः अनुभूयते अतः एव एकत्वव्यामोहः इति भवता उच्यते। एकत्वभ्रमः कुतः भवति? सादृश्य अनुभवेन भवति। सादृश्य अनुभवः कथं जातः? भिन्नकाले वस्तुद्वयं दृष्टं। भिन्नकाले वस्तुद्वयं दृष्टं तयोः वस्तुनोः सादृश्यमस्ति। सादृश्य अनुभवेन एकत्वव्यामोहः भवति इत्युक्तौ तर्हि एतादृश सादृश्य अनुभवः दर्शनद्वय हेतुकः भवति किल। दर्शनद्वय आश्रयः कश्चित् वक्तव्यः न च ज्ञेयेष्वपि घटेषु घटादिषु ज्वालादिषु भेदसाधन प्रमाण उपलभावे। ज्ञेयेष्वपि घटादिषु ज्वालादिषु इव भेदसाधन प्रमाण उपलभावे। ज्ञेयेष्वपि घटादिषु ज्ञेय पदार्थः घटादयः ज्वालादिषु भेदसाधक प्रमाण किंचित् अनुमानमस्ति। विभिन्न वर्तिकादि सामग्री जन्यत्वात् इति अनुमान प्रमाणमस्ति। तादृश भेदसाधन प्रमाणं ज्वालादिषु यत् वर्तते तद्वद् घटादिषु वर्तते वा? नास्ति। घटादिषु वर्तते वा? सः घटः एतस्मात् घटात् भिन्नः इति वक्तुं कोऽपि हेतुरस्ति वा? एवञ्च तादृशप्रमाणं नास्ति इति कृत्वा सादृश्यनिबन्धना इयं प्रत्यभिज्ञा इति वक्तुं न शक्यते। यदपि चेदमुच्यते प्रत्यक्ष अनुमानाभ्यां घटादेः क्षणिकत्वं सिद्ध्यति इति। तत्र बौद्धमतस्य पुनः किञ्चित् प्रस्तावः क्रियते। प्रत्यक्षेण अनुमानेन च घटादेः क्षणिकत्वं सिद्ध्यति। प्रत्यक्षं तावत् वर्तमानार्थविषयम् अवर्तमानान् वस्तुनो व्यावृत्तं स्वविषयम् अवगमयति नीलमिव पीता। प्रत्यक्षस्य अयं स्वभावः व्यक्तिमात्रविषयकत्वम्। प्रत्यक्षस्य अयं स्वभावः व्यक्तिमात्रविषयकत्वम्। अहं वदामि अयं घटः इति मम प्रत्यक्षं भवति। अयं घटः इति प्रत्यक्षं घटत्वावच्छिन्न विषयकम् इति तु स्वीक्रियते। घटसामान्यविषयकं नास्ति। घटत्वाश्रये व्यक्तिविशेषविषयकम्। तत्र किं भवति? वर्तमान अर्थविषयकम् अवर्तमानाद् वस्तुनो व्यावृत्तं स्वविषयम् अवगमयति। अयं घटः इति प्रत्यक्षं किं करोति? अयम् इत्यनेन एतत्कालीनः एतद्देशीयः इति किल अर्थः विवक्षितः। अयम् इत्यनेन एतत्कालीनः एतद्देशीयः इत्यर्थः किल विवक्षितः। तर्हि अवर्तमानाद् वस्तुनः भिन्नः। अवर्तमानाद् वस्तुनः भिन्नत्वेन किं भवति? एतद्देश भिन्नदेश वृत्ति घटात् भिन्नत्वेन अत्र घटम् अवगमयति इदं प्रत्यक्षम्। व्यतिरेकमुखेन वयं तु एवं चिन्तयामः एतत्कालवर्तित्वेन एतद्देशवर्तित्वेन घटं प्रत्यक्षं विषयीकरोति इति वदामः। इदमेव बौद्धपरिभाषया एवम् उच्यते। तत् किं भवति? अवर्तमानाद् वस्तुनो व्यावृत्तो स्वविषयम् अवगमयति नीलमिव पीता। नीलमिव पीता। पीतात् नीलं। पीतात् नीलं व्यावृत्ततया नीलं प्रत्यक्षं नीलं विषयीकरोति। नीलं विषयीकरोति इत्यस्य अर्थः पीतभिन्नत्वेन विषयीकरोति इत्यर्थः। एवञ्च भूतभविष्यद्भ्यां वर्तमानस्य वक्तन्तरत्वम् अवगतं भवति। तर्हि अयं घटः इत्युक्तौ भूतभविष्यद्भ्याम् अयं घटः भिन्नः इति लभ्यते। तर्हि क्षणिकत्वागतम्। अनुमानमपि अर्थक्रियाकारित्वात् सत्त्वाच्च घटादिः क्षणिकः। यदक्षणिकं शशविषाणादि तद् अनर्थकारी असच्च
तथा अंत्यघटक्षणसत्वात् पूर्वघटक्षणसत्वानि विनाशीनि घटक्षणसत्वात् अंत्यघटक्षणसत्ववत् इति। अस्य अर्थः ज्ञायते किल? स्पष्टमस्ति। घटादिः क्षणिकः सत्त्वात् अर्थक्रियाकारित्वात् इत्यस्ति। व्यतिरेकानुमानं सत्त्वम् इत्यस्य विधिरूपत्वम् इत्यर्थः। विधिरूपत्वम् इत्यर्थः। भावत्वं सत्त्वशब्देन विवक्षितम्। अर्थक्रियाकारित्वं नाम सफलत्वम्। अर्थक्रिया इति शब्दः फलपरः इति कुत्रचित् दृष्टमस्ति। अर्थक्रियाकारित्वात् सफलत्वात् तत्र व्यतिरेकव्याप्तिः प्रदर्शिता वर्तते। द्वितीयम् अनुमानं पश्यन्तु, क्षणिकत्वानुमानम्। अन्त्यघटक्षणसत्त्वात् पूर्वघटक्षणसत्त्वानि विनाशीनि। अन्त्यघटक्षणसत्त्वात् पूर्वघटक्षणसत्त्वानि विनाशीनि। अन्त्यघटक्षणसत्त्वमस्ति, ततः पूर्वघटक्षणसत्त्वानि विनाशीनि। घटक्षणसत्त्वात् अन्त्यघटक्षणसत्त्ववत्। अन्त्यघटक्षणसत्त्वं तु नश्यति। अन्त्यघटक्षणसत्त्वं नाम अन्त्यघटक्षणः इति। अन्त्यघटक्षणसत्त्वं नश्यति वा न वा? यदा अतएव अन्त्य इति उच्यते। स्वाविदोत्तरक्षणोत्पत्तिनाशप्रतियोगित्वमस्ति। तस्य यथा स्वाविदोत्तरक्षणोत्पत्तिनाशप्रतियोगित्वं तद्वत् सर्वाणि घटक्षणसत्त्वानि स्वाविदोत्तरक्षणोत्पत्तिः नाशप्रतियोगिनी भवन्ति इति। तच्च कार्यकारणभाव अनुपत्त्यादिभिः पूर्णमेव निरस्तम्। एवं क्षणिकत्वम् उच्यते कार्यकारणभाव असतिप्रतिज्ञोपरोधः योगपद्यमन्यथा। तत्पूर्वम् उत्तरोत्पादे च पूर्वनिरोधात् इति उक्तं किल? उत्तरोत्पादे च पूर्वनिरोधात् असतिप्रतिज्ञोपरोधः योगपद्यमन्यथा इति सूत्रद्वयम् चिन्तनीयम्। ततः परं प्रथमसूत्रमारभ्य 4 सूत्राणि वक्तुं शक्यन्ते। समुदायो हेतुप्राप्तिः इतरेतरप्रत्ययत्वावपन्नविषयेण विशेषात् उत्तरोत्पादे च पूर्वनिरोधात् असतिप्रतिज्ञोपरोधः योगपद्यमन्यथा इति सूत्रैः किमुक्तं? कार्यकारणभावान् असम्भवति क्षणिकत्ववादे। किञ्च प्रत्यक्षगम्य वर्तमानस्य अवर्तमानात् व्यावृत्तिः न वर्तमानस्य वर्तमानत्वं न अवगम्यते। अवर्तमानात् वर्तमानस्य व्यावृत्तिः वर्तते किल? अवर्तमानात् वर्तमानस्य यो भेदः, अवर्तमानात् वर्तमानस्य भेदः प्रत्यक्षगम्यः। सः वर्तमानस्य वस्तुन्तरत्वं न अवगमयति। वर्तमानस्य वस्तुन्तरत्वं न अवगमयति, किन्तु वर्तमानकाले योगित्वं वदति। वर्तमान प्रत्यक्षगम्य वर्तमानस्य अवर्तमानात् व्यावृत्तिः इत्युक्तौ वर्तमानत्वम् अस्ति इति प्रतिपादयति तावदेव। वस्तुभेदं तु नावगमयति। किं भवति? धर्मभेदम् अवगमयति, धर्मभेदं नावगमयति। अत्र अवर्तमानत्वधर्मः तत्र नास्ति इति प्रतिपादयति। अवर्तमानत्वाभावं तत्र नाम वर्तमानत्वं तत्र विषयीकरोति। तावता वस्तुभेदः धर्मभेदः नावगम्यते। तावत् न च तावता वस्तुन्तरत्वं सिद्ध्यति, तस्यैव कालान्तरयोगसम्भवः। तत्र अवर्तमानभेदः ज्ञायते इत्यनेन इदं वस्तु तद् अवर्तमानवस्तुतः भिन्नम् इति नास्ति।